वसो ममाहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुप् जगत्यनुष्टुप् पङ्क्त्यास बृहत्सुष्णीहा ककुब्सूचिभिः संयन्तु त्वा द्विपदा जास्य चतुष्पदा त्रिपदा जास षट्पदा विछन्दा जास छन्दा सूचिभिः संयन्तु त्वा सस्तोमाः सह छन्दस आवृता सह प्रमारिकयः व्याः पूर्वे खां पन्थामनुदृश्य धीरायन्माले वीरेरत्यो स्मेन्न जज्जाग्रतो दूरमुदेति देवं तदुसुप्तस्य तथैवेति दूरङ्गमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तो जैन्यक्रमाण्यपसो मणि किनो यज्ञे कृणवन्तो विदथे कुधीरा जदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतस्य जज्योन्तिरमृतं प्रजासु यस्मान्नरिते किंचन क्रम क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत परिगृहीतममृतेन सर्वम् येन जगस्ताजते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगो कि अस्मिन् प्रतिष्ठिता रत्नाभाविवारा असमिष्यचित गो सर्वमोतं प्रजाना तन्मे मनः शिवसङ्कल्पमस्तु सुखारतिरस्वानिवय मनुख्यानने नियतेभिर्वस्माजिन इव हृत्प्रतिष्ठं जदजिरं जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु।